ऊर्जा साक्षरता प्रशिक्षणस्य मॉड्यूल पंचमे पुनः स्वागतम्। एतावता भवन्तः स्वस्य ऊर्जा उपभोगस्य परिमाणं कथं करणीयम् इति ज्ञातवन्तः, परन्तु तस्याः ऊर्जायाः परिणामेन पर्यावरणस्य क्षतिः अपि भवति। यथा मया पूर्वमुक्तं यत् ऊर्जा अङ्गारस्य पदचिह्नम् अस्ति। अस्मिन् मॉड्यूल् मध्ये वयं ज्ञातुं प्रयतामः यत् भवतः अङ्गारस्य पदचिह्नं कियत् अस्ति इति। भवतः अङ्गारस्य पदचिह्नं कियत् अस्ति इति ज्ञातुम् उत्साहितो वा? अतीव रोचकसूचना वा सूचनाखण्डः यत् भवद्भिः ज्ञातव्यः। भवतः अस्य पदचिह्नं साधु, अतः एताम् अवधारणां स्थापयामः। वयं कथम् अस्माकं कार्बन पदचिह्नं मापयामः। वयं याम् ऊर्जाम् उपयुञ्ज्महे तस्याः प्रायः 85% भागः अङ्गारः, तैलः, गैस् इत्यादिभ्यः कार्बन आधारित इन्धनेभ्यः आगच्छति इति। 80 तः 85% पर्यन्तम् इति वयं पूर्वतन मॉड्यूल् मध्ये दृष्टवन्तः। अतः एते सर्वे इन्धनाः अङ्गारः वा तैलं वा अनिलो वा कार्बन निर्मिताः एव सन्ति। अतः कार्बन एव एतेषां सर्वेषाम् इंधन अङ्गारस्य, तैलस्य, अनिलस्य च आधाराणुः अस्ति। अतः वयं याम् ऊर्जाम् उपयुञ्ज्महे तस्याः 85% भागः कार्बन आधारित इन्धनात् आगच्छति। भवन्तः जानन्ति, तं स्मरन्तु। अतः यदा वयम् एताम् ऊर्जाम् उपयुञ्ज्महे तदा कार्बन इत्यस्य समीकरणं किं भविष्यति? यदा वयं एल्पीजी दहामः यत् कार्बन आधारितम् इन्धनमस्ति। यदा वयम् अस्माकं वाहनेषु पेट्रोल डीजल च दहामः, यदा वयं विद्युत् उत्पादनार्थम् अङ्गारं दहामः तदा किं भवति? किं भविष्यति? एतत् सर्वम् अतीव सरलम् अस्ति। किं भवति? यदा भवन्तः कस्मिन् अपि इन्धनस्य कार्बन दहन्ति तदा तत् प्राणवायुना सह संयोजितं भवति। तदा च यत् परिणम्यते तत् अङ्गाराम्लं तथा ऊर्जा च भवति। अतः ऊर्जा भवता उपयुज्यते तथा च अङ्गाराम्लाय किं भवति? उत्सर्जितं भवति, वायुमण्डले च गच्छति। तत् कार्बन समीकरणम् अस्ति। कार्बन प्लस ऑक्सीजन इतीदम् अङ्गाराम्लवायुः ऊर्जायुतम् इत्यस्य समम् अस्ति। स्मर्यतां यत् अङ्गाराम्लवायुः केवलं वायुमण्डले गन्तुं त्यक्तं भवति। अतः तर्हि भवतः अङ्गारपदचिह्नं किम्? अङ्गारपदचिह्नं सम्पूर्णम् उत्सर्जनस्य परिमाणम् अस्ति। अङ्गाराम्लवायुः सर्वाधिकमहत्त्वपूर्णः अथवा अधिकपरिमाणेन उत्सर्जितः वर्तते। परन्तु अङ्गाराम्लवायोः परम् अन्येषु वायुषु मीथेन्, नाइट्रस् ऑक्साइड् च सन्ति। सर्वमेकत्र हरिद्गृहवायुः इति उच्यते। किमुच्यते? हरिद्गृहवायवः। किमर्थम्? यतः तैः हरिद्गृहप्रभावः भवति। हरिद्गृहप्रभावः कः? हरिद्गृहप्रभावः तापं वर्धयितुं कारणं भविष्यति। तापशक्तेः वर्धनं हरिद्गृहप्रभावः भवति। अतः एते सर्वे हरिद्गृहवायवः तापशक्तिवर्धनस्य कारणं भविष्यन्ति। अतः ते हरिद्गृहवायवः इति उच्यन्ते। अङ्गाराम्लवायुः अत्यन्तम् अधिकमात्रायाम् उत्सर्जनं भवति। अतः अङ्गाराम्लवायुः सर्वाधिकमहत्त्वपूर्णो हरिद्गृहवायुः अस्ति। तथा च अधिकांशम् उत्सर्जनम् अङ्गाराम्लवायोः समतुल्यस्य दृष्ट्या निर्दिश्यते। अस्तु वा? अस्माभिः कस्य अङ्गारपदचिह्नस्य चिन्ता कर्तव्या? अस्माभिः अस्माकं व्यक्तिगत अङ्गारपदचिह्नस्य चिन्ता कर्तव्या, संस्थायाः अङ्गारपदचिह्नस्य, उत्पादनस्य अङ्गारपदचिह्नस्य, देशस्य अङ्गारपदचिह्नस्य च चिन्ता कर्तव्या। मम व्यक्तिगतस्य, मम संस्थायाः, मम राज्यस्य, मम देशस्य, समग्र विश्वस्य अङ्गारपदचिह्नं कियत् अस्ति? अतः अङ्गारपदचिह्नम् एतादृशम् अस्ति। एषः एव अङ्गारपदचिह्नस्य विचारः। अधुना अङ्गाराम्लवायोः उत्सर्जनस्य उत्तरदायकानि कार्याणि कानि सन्ति? अवश्यं वयं जानीमः। परिवहनस्य उत्तरदायित्वं भवति। किमर्थम्? यतः वयं पेट्रोल डीजल च दहामः। कार्बन डाइऑक्साइड उत्सर्जनस्य उत्तरदायी पाकशाला भवति। किमर्थम्? यतः वयं एल्पीजी दहामः। इदं कार्बन इत्यस्य स्रोतः अस्ति। अङ्गाराम्लवायोः उत्सर्जनस्य कारणं विद्युत् उपभोगः भवति। किमर्थम्? यतः अधिकांशं विद्युत् अङ्गारस्य दहनेन उत्पद्यते यत् कार्बन इत्यस्य स्रोतः अस्ति। अङ्गाराम्लवायोः योगदानस्य उत्तरदायित्वं निर्माणस्यापि अस्ति। किमर्थम्? यतः वयं सीमेण्ट् इत्यस्य उपयोगं कुर्मः, लोहस्य उपयोगं कुर्मः, एतावता सामग्रीणाम् उपयोगं कुर्मः, तथा च एतेषाम् उत्पादनार्थम् ऊर्जायाः आवश्यकता वर्तते। अतः एव निर्माणम् अपि अङ्गाराम्लवायोः उत्सर्जनस्य उत्तरदायी भवति। खाद्यनिर्माणं कार्बन डाइऑक्साइड् इत्यस्य उत्तरदायी भवति। विशेषतः आधुनिकभोजनेषु वयं यथा उत्पादयामः तथा च यत्र वयं बहुभिः तन्त्रैः बहुभिः यन्त्रैः सह कृषिं कुर्मः, येषाम् उपयोगं वयं कुर्मः, ते सर्वे अङ्गाराम्लवायोः उत्सर्जनस्य उत्तरदायिनः भवन्ति।
अतः भवतः मम च सकल अंगारपदचिह्नम् अस्य सर्वस्य अंगारपदचिह्नस्य योगः एव। परिवहनस्य कारणात्, विद्युत् कारणात्, पाकस्य कारणात्, सम्पुटितभोजनस्य, मांसस्य, निर्माणसामग्रीणां सामग्रीणां पुनः पुनः प्रयोगात्, उत्पादनानाम् उपयोगस्य कारणात् अस्ति। अंगारपदचिह्नस्य उत्तरदायित्वं सर्वं भवति। अतः एतानि सर्वाणि वस्तूनि तैलम्, अंगारः, अनिलः, मृत्तैलं सर्वं भवतः अंगारपदचिह्नस्य उत्तरदायिनः भवन्ति। न केवलम् एतैः, केचन प्राकृतिकाः अंगाराम्ल उत्सर्जनाः अपि सन्ति। यदा जैवद्रव्यं वा अन्नधान्यं वा विघटितं भवति, यस्य परिणामेन अंगाराम्ल उत्सर्जनं भवति। अतः तत् प्राकृतिकरूपेण अपि भवति। तथा च एकः महत्त्वपूर्णः विषयः भवद्भिः अवलोकितव्यः यत् खाद्य उपयोगः अधुना अंगाराम्ल उत्सर्जनस्य महत्त्वपूर्ण योगदानं ददाति। यथा यदि भवान् शाकाहारी भोजनं खादति, यदि भवान् शाकं फलं च खादति, तर्हि भवतः अंगाराम्लपदचिह्नम् अतीव अल्पं भवति। संभवतः प्रति किलोग्राम भोजनं प्रायः 1 किलोग्राम भवति। परन्तु यदि भवान् मांसस्य उपयोगं करोति, तर्हि भवतः अंगाराम्लस्य उत्सर्जनं प्रति किलोग्राम खाद्यस्य उत्पादनार्थम् अतीव अधिकं भवति। तथा च एतत् अस्मिन् कोष्टके अस्ति। साधु पुनः अंगाराम्लवायोः ऊर्जायाः वा कारणम् एतानि सर्वाणि क्षेत्राणि भवन्ति यानि मया उक्तानि। अंगार, तैल, अनिल, मृत्तैल निर्माणानि एतानि सर्वाणि वस्तूनि च। हरितगृहवायोः उत्सर्जनस्य अथवा अहं वदामि कार्बन डाइऑक्साइड उत्सर्जनस्य प्रायः सकल अंगाराम्लवायोः उत्सर्जनस्य 75%, 73.2, परन्तु केवलं स्मरणार्थं स्मरामः यत् सम्पूर्णोत्सर्जनस्य 75% ऊर्जायाः उपयोगात् एव अस्ति। 75% अतीव उच्चा संख्या अस्ति। अंगाराम्लवायोः उत्सर्जनस्य 75% भागाय कोल, पेट्रोल, डीजल, एलपीजी, सीएनजी च योगदानं ददति। तथा वयं सर्वे तस्य उपयोगं कुर्मः। अतः वयं सर्वे मुख्यतया वायुमण्डले अंगाराम्लवायुम् उत्सर्जयामः। साधु तत् कियत् परिमाणं, तत् कियत् वयं कुर्मः इति स्मर्तुम् अहम् अङ्गुष्ठनियमान् दास्यामि। अतः उदाहरणार्थं यदि भवान् एकं विद्युत् घटकम् उपयुङ्क्ते, तर्हि भवान् 1 किलोग्राम् अंगाराम्लाय योगदानं ददाति। विद्युच्छक्तेः प्रत्येकं घटकं 1 किलोग्राम् CO2 उत्सर्जयति। अतः यदि भवतः विद्युत् देयकं 300 यूनिट् भवति, तर्हि प्रतिमासं केवलं विद्युतः कारणात् 300 किलोग्राम् अंगाराम्लवायुम् उत्सर्जयितुं भवतः उत्तरदायित्वं भवति। पेट्रोल, डीजल अनयोः कारणेन अंगाराम्लवायोः उत्सर्जनम् 1 लीटर् पेट्रोल वा 1 लीटर् डीजल वा 3 किलोग्राम् अंगाराम्लवायोः उत्सर्जनस्य समम् अस्ति। 1 लीटर् पेट्रोल समं 3 किलोग्राम् CO2 उत्सर्जनम्। अतः यदि भवान् प्रतिमासं 10 लीटर् पेट्रोल इत्यस्य उपयोगं करोति अथवा प्रतिमासं 100 लीटर् पेट्रोल इत्यस्य उपयोगं करोति, तर्हि 100 लीटर् 300 किलोग्राम् अंगाराम्लवायुम् उत्सर्जयति। अहो देवा, तत् बह्वभवत्। एलपीजी इत्यस्य परिणामतः अपि अंगाराम्लवायोः उत्सर्जनं भवति। 1 किलोग्राम् एलपीजी प्रायः 3 किलोग्राम् अंगाराम्लवायोः उत्सर्जनस्य समं भवति। सम्यक् वा? अतः यदि भवान् एलपीजी इत्यस्य 1 सिलिण्डर् उपयुङ्क्ते यत् 14 किलोग्राम् भवति, ततः 14 गुणयतु 3 भवतः पाकशालातः प्रतिमासं 42 किलोग्राम् CO2 उत्सर्जितं भवति भवतः भोजनस्य पाकस्य कारणात्। विस्मितो वा? एतावत् CO2 उत्सर्जनम् अस्माकं कारणेन भवति। उदाहरणं गृहीत्वा सम्पूर्णं गणितं कुर्मः। प्रतिमासं भवता कियत् अंगाराम्लवायोः योगदानं भवति? अतः वयं मासे 10 लीटर् पेट्रोल इत्यस्य उपयोगं कुर्मः इति कल्पयामः यत् वयम् एकस्मिन् मासे 200 यूनिट् विद्युत् 1 एलपीजी गैस् सिलिण्डर् च उपयुञ्ज्महे। पुनः एताः अतीव मध्यमाः संख्याः सन्ति। अहं निश्चयेन वदामि, बहवः जनाः सन्ति ये बहु अधिकमात्रायां विद्युत्, बहु अधिकमात्रायां पेट्रोल, डीजल, बहु अधिकमात्रायाम् अनिलस्य च उपयोगं कुर्वन्ति। एताः अतीव मध्यमसंख्याः। केवलं भवतः नेत्राणि उद्घाटयितुं वयं किं कुर्मः इति। साधु, अतः अधुना गणनां कुर्मः। अङ्गुष्ठनियमं वयं जानीमः। 1 लीटर् पेट्रोल 3 किलोग्राम् भवति।
अस्ति, विद्युच्छक्तेः एकः घटकः 1 किलोग्राम् CO2 अस्ति, 1 किलोग्राम् LPG अत्र 3 किलोग्राम् अस्ति। एतेन सह सम्यक् गणनां कुर्मः। अतः 1 लीटर् पेट्रोल् 3 किलोग्राम् CO2 भवति। अतः 10 लीटर् पेट्रोल् इत्युक्ते 3 गुणयतु 10 30 किलोग्राम् अङ्गाराम्लस्य समतुल्यम् अस्ति। अस्माभिः तत् अङ्गाराम्लस्य समतुल्यम् इति वक्तव्यं, यतोहि अन्ये वायवः अपि भवितुम् अर्हन्ति, परन्तु एतत् 30 किलोग्राम् अङ्गाराम्लवायोः समम् अस्ति। विद्युच्छक्तेः एकं घटकम् 1 किलोग्राम् अङ्गाराम्लवायुः अस्ति। अतः 200 यूनिट् विद्युत् प्रतिमासं 200 किलोग्राम् अङ्गाराम्लवायुः भवति। 1 किलोग्राम् LPG 3 किलोग्राम् CO2 इत्यस्य समानम्। अतः 14 किलोग्राम् LPG 240 किलोग्राम् अङ्गाराम्लवायोः उत्सर्जनस्य समानम् अस्ति। अतः एतत् भिन्नभिन्नस्रोताभ्यः अस्ति। तान् सर्वान् एकत्र स्थापयित्वा तस्य संयोजनं कुर्मः। निश्वासं धारयन्तु। 30 संयोजनं 200 संयोजनं 240 इति प्रतिमासं 270 किलोग्राम् अङ्गाराम्लवायोः समतुल्यम्। भवन्तः जानन्ति किम्? भवतः गृहात् प्रतिमासं वा कियत् अवकरस्य उत्पादनं भवति? भवतु प्रतिदिनं 1 किलोग्राम् अवकरान्, तेन च प्रतिमासं 30 किलोग्राम् अवकराः भविष्यन्ति। केवलं 30 किलोग्राम् भवतु 50 किलोग्राम् भवतु 60 किलोग्राम्, परन्तु भवन्तः यत् अङ्गाराम्लवायुं वायुमण्डले उत्सर्जयन्ति तत् पश्यन्तु। प्रतिमासं 200 किलोग्राम् 300 किलोग्राम् 500 किलोग्राम् अङ्गाराम्लवायुः भवति, तथा च वायुमण्डले उपरि गच्छति। पुनः पुनः अतिरिक्तसमये सञ्चयः एव भवति। प्रतिमासं सञ्चितं भवति। भवन्तः च अहं च तत् न पश्यामः अपि। किं न आश्चर्यम्? आश्चर्यजनकञ्च। वयं यत् अवकरम् उत्पादयामः तत् द्रष्टुं शक्नुमः, परन्तु वयं यत् अवकरान् उत्पादयामः आजीवनं वातावरणे जीवामः च तत् द्रष्टुं न शक्नुमः। अवकराणां परिमाणं न अपि साक्षात् कृतं च। मध्यमव्यक्तिना प्रतिवासं शतशः किलोग्राम् CO2 भवति। धनिकः दूषितः पुरुषः अहं दूषितम् इति शब्दं प्रयुञ्जामि, सः अवश्यमेव बहु अधिकं 500 किलोग्राम् उपयुज्यते। प्रतिमासं 1000 किलोग्राम् CO2 उत्सर्जयति। अतः यदि भवान् बहु ऊर्जां प्रयुङ्क्ते तर्हि भवान् सत्पुरुषः नास्ति। मम परिभाषायां भवान् अधिकः दूषितः व्यक्तिः अस्ति। अतः भवान् कीदृशः व्यक्तिः इति अवलोकयतु। अधुना अग्रे गच्छामः। अतः अधुना भवतः अङ्गारपदचिह्नं ज्ञात्वा मम प्रियप्रश्नः, भवतः कारणेन प्रतिमासं कियत् अङ्गाराम्लवायुः निर्गच्छति इति ज्ञात्वा भवतः मनसि किमागच्छति? भवन्तः तस्य विषये उत्तमम् अनुभवन्ति वा? ओहो, अहं प्रतिमासम् एतावत् अङ्गाराम्लवायुं वायुमण्डले स्थापयामि इति, अथवा तस्य विषये दुःखं भविष्यति वा? अहो देव, मम कारणात् प्रतिमासम् एतावत् अङ्गाराम्लवायुः उत्सर्जितः भवति इति। केवलं स्वयमेव अवलोकयतु यत् भवतः अन्तः कः भावः आगच्छति इति। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बाम्बे इत्यनेन अनुवादितं डब् च कृतम् अस्ति।